अहं श्रीविष्णुसहस्रनामस्तोत्रम्। ॐ श्रीपरमात्मने नमः। श्रीविष्णुसहस्रनामस्तोत्रम्। जस्य स्वर्णमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानां मादिभूताय भूभृते अनेकरूपाय विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं देवतं लोकं किं व्याप्येकं परायणं स्वबन्तः कं कर्म चन्तं प्राप्नुयान्मानवः शुभं। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्मसंसारबन्धनात्। श्रीभीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्वबन्मामसहस्रेणं पुरुषः सततोत्थितः तमेव चार्चयन्नित्यं भक्त्या पुरुषमव्ययम् ध्यायान्स्वबन्मामस्यां च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्वबन्मित्यं सर्वदुःखातिको भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भुतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैर्चेन्मरः सदा। परमं जो महत्तेज परमं जो महत्तपः परमं जो महद्ब्रह्म परमं ज परायणं पवित्राणां पवित्रं जो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां जो व्ययहत्पिता जतः सर्वाणि भूतानि भवन्त्यादि जुगागमे यस्मिं च प्रलयं जान्ति पुनरेव जुगक्षये तस्य लोको प्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम्। जानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमन्त्रस्य श्रीभगवान् वेदव्यासऋषिः अनुष्टुप् छन्दः श्रीसर्वशक्तिमत् पुरुषोत्तम श्रीजगन्नाथदेवस्य चरणारविन्दप्रीतये कीर्तने विनियोगः। अथ ध्यानम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं
लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुभवभयहरं सर्वलोकैकनाथम्। प्रार्थना। शङ्खचक्रस्य किरीटकुण्डलं सपीतवस्त्रं सरसिरुहेक्षणं सहारवक्षः स्थलकौष्मभत्यं नमामि विष्णुशिरसं चतुर्भुजम्। ॐ विश्वं विष्णुवर्षट्टकारो भूतभव्यभवत् प्रभु भूतकृद् भूतभृद्भावो भूतात्मा भूतभावनः पुतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एवच जोगो जोगविदां नेतां पुरुषेश्वरः नारसिंहः वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः शिवः स्थाणुभूतादीनि धीरव्ययाः संभवो भावनो भत्ता प्रभावः प्रभरीश्वरः स्वयंभू शम्भुरादित्यः पुष्कराख्यो महाश्वनः अनादिनधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो अमरप्रभु विश्वकर्मा मनुस्त्वष्टा स्थविष्ठः स्थविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताख्यः प्रतर्दनः प्रभूतस्त्रीककुबधाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापितः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो वीर्मयी धन्वी मेधावी विन्मयतमः अनुत्तमो दुराधर्ष कृतज्ञ कृतिरात्मवान् सुरेश शरणं श्रमं विश्वरेताः प्रजाभवः अहं संवत्सरो व्यालः प्रत्ययं सर्वदर्शनः अजः सर्वेश्वर सिद्धि सर्वादिरच्युतः वृषा कपिरमेयात्मा सर्वयोगविनिस्तृतः वसुर्वसुमनाः सत्यः सन्मितः समः अमोघ पुण्डरीकाख्यो वृषकर्मा वृषाकृतः रुद्रो बहुशिरा बहुविश्वजोनिः शुचस्रवः अमृतः शाश्वतः स्थाणुवराहोरः महतपः सर्वग सर्वविद्भानुविश्वकर्षेणो जनार्दनः वेदो वेदविद्यवाङ्गो वेदाङ्गो वेदवित्कवः लोकधाख्य सुराधख्यो धर्माध्यक्ष कृताकृतः चतुर्राम चतुर्दष्टस्त्रिभुजः भ्राजिष्णु भोजनं भोक्ता सहिष्णुं जगदीजः
अनघो बीजयो जेता विश्वजनैः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघः शुचिरुज्जितः अतीन्द्रसङ्गः सर्गो धृतात्मा नियमो जमा वेदो वेद्यः सदा जोगी वीरः माधवो मधु अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धि महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमानमेयात्मा महाद्रिदुक् महेश्वासो महिर्भर्ता श्रीनिवासः सतागतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविन्दात्पति मरीचोदर्मनोहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभ्यः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक् सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मुषृणं शास्ता विश्रुताम्र सुरारिः गुरुत्तमो धाम सत्यं सत्यपरात्मा निमिषोह निमिषाश्रग्विवाचस्पतिरुदारधीः अग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमर्धा विश्वात्मा सहस्राख्यः सहस्रपात् आवर्तनो निवृत्तामा संवृतः संप्रमर्दनः अहं संवर्तको बह्निरनीलौ धरणीधर सुप्रसादः प्रसात्मात्मा विश्वभृग् विभुः सत्कर्ता सत्कृतः साधुजर्नुनारायणो नरः असंख्यो यो अप्रमेयात्मा शिष्टकृच्छ्रुचिः सिद्धार्थ सिद्धसंकल्पः सिद्धिसाधनः वृषाहि वृषभे विष्णु वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतुसागरः सुभ्रुजो दुर्धरो वाग्मी महेन्द्रो वासुदो वसुः नैकरूपो बृहद्रूपः सिपिबृष्ठः प्रकाशनः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः रुद्धस्पष्टाक्षरो मन्त्रश्चन्दांशुभास्करद्युतिः अमृतांश्रुदभवो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपरात्मः भूतभव्यभवन्नाथः पवनः पावनो नळः कामः कामत्कृतः कान्तः कामः कामप्रदः प्रभुः जुगादिकृद जुगाद्वत्तो नैकमायो महाशनः अदृश्यो अव्यक्तरूपश्च सहस्रजीदनन्तजित् इष्टोऽभिष्टिश्चिष्टेष्ट श्रीखण्डी नहुषो वृषः
नोधः नेद्रो नेधत्कृतकार्ता विश्वबाहुर्महीधरः अच्युतप्रथितः प्राणः प्राणदो वासवानुजः अपाङ्निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्दस्कन्दधरो धुर्जो वरोदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तरः सुरः सौरिर्जनेश्वरः अनुकूलः शतावर्तः पद्मिनीवेक्षणः पद्मनाभोरबिन्दाख्यः पद्मगर्भः शरीरभृत् महर्धिराधो वृद्धात्मा महाख्यो गरुडध्वज अतुलः शरभ्यो भीमः समयज्ञो हविर्हरः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विख्यरो रोहितो मार्गो हेतुर्दामोदरं हसः महीधरो महाभागो वेगवानामितासनः उद्भवक्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवस्याये व्यवस्थान संस्थानस्थानतो ध्रुव परिद्धि परमस्पष्टस्मष्टपुष्टः शुभेक्षणः रामो विरामो विरतो मार्गो नेयो नयो अन्नयः वीरः शक्तिमातं श्रेष्ठो धर्मो धर्मविदुर्तमः वैकुण्ठपुरुषः प्राणः प्राणादः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरध्वक्षजः ऋतुसुदर्शनः कालः परमेष्ठी परिग्रहः उग्र सर्वस्वरो दक्ष्यो विश्रामो विश्वदक्षिणः विस्तरः स्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थो अनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णः स्थविष्ठो भूर्धर्मर्जुपो महामखः नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः यज्ञो युज्यो महाजश्च त्यनुः सन्त्रासता गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुब्रतः सुमुखः सूक्ष्म सुघोषः सुखदः सुहृत मनोहर जितेन्द्रोद्ध वीरबाहुर्दारणः स्वापनः स्वबोष्यो व्यापी नैकात्मा नैकर्कर्मकृत वश्चरो वश्ची रत्नगर्भो दश्वेरनः धर्मकृद्धमी सत्सत्क्षरमक्षरम् अभिज्ञाता सहस्रांशु विधाता कृतलक्षणः गभस्ति नेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः
आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिगोर्ता ज्ञानगम्यं पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमोत्पो अमुत्पः सोमपुरुजित पुरुषोत्तमः विनयो जयः सत्यसन्धो दार्शाः सात्वतां पतिः जीवो विनयताक्षाखी मुकुन्दोऽस्मितवित्तन्मः अम्भो निधिरन्ताम महोदधिशयोऽन्तकः अजो महाः स्वाभाभ्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मान्तिबत्मः महर्षि कपिलाचार्यः कृतज्ञो मेदिनीपति त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकुरुत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चन्तगदाधरः वेदाः स्वाङ्गोजितः कृष्णो द्रुतः सङ्कर्षणाच्युतः वरुणो वारुणो वृक्षः पुष्कराख्यो महामनः भगवान् भगहानिन्दी वनमाळी हलायुधः आदित्यो ज्योतिरदित्यः सहिष्णुगर्तिसतमः सुधन्वा खण्डपरा शुर्दारुणो द्रवीणप्रदः दिवः स्पृक् सर्वदृग व्यासो वाचस्पतिरजोनिजः त्रिमासा सामगः सामनिर्वाणं भेषजं विशक् सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिपरायणम् शुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेशयः गोहितो गोपर्तिगोप्ता वृषभाख्यो वृषोप्रियः अनिवर्ति निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिद्भः श्रीवत्सवख्या श्रीवासः श्रीपति श्रीमतांबरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधः श्रीविभाभन श्रीधरः श्रीकरः श्रेयांः श्रीमालोकनयाश्च स्वक्षः स्वङ्गः सतानन्दो नन्दिज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्मसंशय उदीर्णः सर्वतश्चक्षुरनिशः शाश्वतस्थिरः भूषयो भूषणो भूतिविशोक शोकनाशनः अचिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितवन्तमः कालनेमि नीर्हा वीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकस्य केशवः केशिहा हरिः कामदेवः कामपालः कामिकान्तः कृतागमः अनिर्देश्य विष्णु वीरोन्तनो धनञ्जयः
ब्रह्मण्यो ब्रह्मकृद ब्रह्मा ब्रह्मं ब्रह्मविवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महान्मनो महाकर्मा महातेजा महोरगः महानतुर्महाजज्वा महोजज्ञ महाहविः स्तभ्यः स्तवप्रियः स्तोता स्तुतिः स्तोतारुणप्रियः पूर्णः पुरायता पुण्यपुण्यकीर्तिरनामयः मनोजवस्थिर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गतिः सत्कर्तोः सता सद्भूतः सत्परायणः स्वरसेनो जदुर्श्रेष्ठः सन्निवास सुजो सुजामुनः भूतावासो वासुदेवः सर्वासुनीलयो नळः दर्पः दर्पदो दृप्तो दुर्धरो अथा पराजितः विश्वमूर्तिमहामूर्तिदीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः सत्मूर्तिः सनातनः एकोनेको सर्वकः सबः कः किं जत्तत् पद्मानुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः स्ववर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी विरह विषमः शून्यो घृताशिरश्चलश्चल अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधाजो धन्यः सत्यमेधाधराधरः तेजो वृक्षोद्युतधर सर्वशस्त्रभृताबरं प्रगहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्व्यूहश्चतुर्गतिः चतुरामा चतुर्भावश्चतुर्भो वेदविदेकपात समावर्तो अनिवृतोत्मां दुर्जयो दुरतितमः दुर्लभो दुर्गमो दुर्गो दुरावशो दुरारिः शुभांगो लोकसागरंगः सुतन्तस्तनवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजन्सनः शृङ्गी जयन्त सर्वविजयी सुवर्णबिन्दुरभ्योभ्यः सर्वभागीश्वरेश्वरः महाह्रदो महागर्तो महाभूतो महानिधिः कुमुदकुन्दरकुन्दपर्जन्याः पावनो अनिलः अमृतांशो अमृतवपुः सर्वज्ञं सर्वतोमुख सुलभः सुव्रतः सिद्धशत्रुजिच्छन्नुतापनः न्यग्रोध दुर्मूरो अश्वत्थश्चाणुरान्ध्रनिषूर्दनः
सहस्रार्ची सप्तजिह्वो सप्तेध्याः सप्तवाहनः अमूर्तिरनघोचिन्त्यो भयनाशनः अणुबृहत्कृशः स्थूलो गुणभृन्निगुणो महान् अधृतः स्वधृतः श्वासः प्राग्वंशो वंशवर्धनः भारभृकर्धितो योगी योगीशः सर्वकामात् आश्रमः श्रमणः ख्यामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमायितादमः अपराजितः सर्वसहो नियन्ता नियमोज्जमः सत्त्ववान् सात्विक सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियाहोहाः प्रियकृतप्रीतवर्धनः विहाय सगतिज्योतिः सुरुचिहृतभृक् विभुः रविवृरोचनः सूर्यः सविता रविलोचनः अनन्तो हृद्भृगभोक्त सुखदो नैकजोग्रहजः अनिर्वर्णो सदामर्षि लोकाधिष्ठानमद्भृतः सनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्ति कृष्वस्ति स्वस्तिभृक् स्वस्ति दक्षिणः अर्रौद्रकुण्डलीचर्निवृत्तमृजितशासनः सद्वातिगः शब्दातिगः शब्दशः शिशिरशर्वरिकः अन्त्ररूपेषणो दक्षो दक्षिणख्यमीणाम्बरः विद्वत्त्वमो वितभयोः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो द्वशुप्ननाशनः विरहारक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपो अनन्तश्रीजिर्तमन्तभ्यर्यापः चतुरश्रो गभीरात्मा विदिशो व्यादिशो दिशः अनार्दिभ्रुव्योः लक्ष्मीशुबीरो रुचिराङ्गदः जननो जन्मार्दिभ्रीमो भीमपरातमः अधारनीळयो याधात्ता पुष्पहासः प्रजागरः उद्वर्गः सत्पथारचारः प्राणदः प्रणवपणः रमाणं प्राणनीळयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युर्जरातिगः भ्रूमश्वाहश्वस्त्वरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्तर्ज्यो यज्ञाज्ञो यज्ञवाहनः यज्ञभृत् यज्ञकृद् यज्ञी यज्ञभृग् यज्ञसाधनः यज्ञान्तकृद् यज्ञगुह्यमन्नमन्नाद एव च आत्मजोनिः स्वयं जातो वैख्यानः सामगायनः देवकीनन्दन स्रष्टाखिणी क्षितिश्च पापनाशनः
शंख भ्रुनंदकी चन्नी सांगर्ध्वना गदाधरः रथांगपाणिरख्योभ्यः सर्वप्रहरणायुधः सर्वप्रहारुणायुध ओं नम इति जं इदं कीर्तनीयस्य केशवस्य महात्मनः नाम्ना सहस्रं दिव्यानामशेषेण परिकीर्त्ययेत् कृष्णाय वासुदेवकाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः. I'm so sorry for my all mistakes that I have done during this course, and I would request you to forgive me.